गिरिशं कापिचाकशि यामिशं गिरिशद्धहस्ते विवर्षस्तवे शिवां गिरित्रतां कुरुमायिगुं श्रीपुरुषं जगते शिवेन वचसा त्वागिरिशा चावदामसि यतानः सर्वमिज्जगदयश्वगुं सुमनासते अद्य वोचतति वक्ता प्रथमो दैव्योऽभिषक् अहीकश्च सर्वान् जम्भयन् सर्वाश्चयातु धान्यः असौ यस्ताम्रो अरुणौ तवभ्रुस्तु मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वै शागुम्भे दैमहे असौ यो ಪರ್ಯಾಯ ಜನ ಮಸ್ಲೋಕ್ಯಾಯ ಚ ಸಾನ್ಯಾಯ ಜನ ಮೋಹನ್ಯಾಯ
कर्मिने च वरुणिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रमुषाय च नमो दूताय च प्रगताय च नमो निषङ्गिने च श्रीमते च नमः स्त्रीक्षे च वेचायुधिने च नमः स्वायुधाय च सुदर्पणे च नमः श्रुत्याय च पत्याय च नमः काद्याय च लीप्याय च नमः सूद्याय च नरस्याय च नमो नाद्याय च वैषन्ताय च नमः कूप्याय च पत्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च कव्याय च नमो वाद्याय च रेष्म्याय च नमो वासव्याय च वासुभाय च यजामहे सुगन्धिं पुष्टिवर्धनम् ॐ आरुह्य विभवन्तम्।
अग्रे बदाय च दूरे बदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोगवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्थीर्याय च भूर्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोतरणाय च नमः आकार्याय च लाढ्याय च नमः सर्व्याय च पेर्याय च नमः सिकत्याय च प्रभार्याय च ्याय च प्रपद्याय च नमः किंशिराय च शयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमः स्तन्याय च कीर्त्याय च नमः कार्याय च परेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः